हेलो, नमस्ते नमस्ते। विषये किञ्चित् चर्चां करिष्यामः। तत्र ह्यः कश्चन प्रश्नः प्रेषितः, मया पूर्वमेव उक्तमिति मन्ये। एकः प्रश्नः आसीत् अविद्याविषये। अविद्या इस् द काज् आफ् राग द्वेष अण्ड् अस्मिता, सो अविद्या केनाट् बि वेल्कम्। अविद्या अपियर्स् टु बि इनेविटेबल् एस् रेड् इन् ईशोपनिषत्। इफ् समथिङ्ग् केनाट् बि अवाय्डेड्, where is the question of welcoming or not? Tatra maya hyah yaduktam avidya tavat lokayatrayah avashyam apekshita, avidya bhave lokayatrayah na pravartate। तस्मात् लोकयात्रायाः कृते अपेक्षिता या अविद्या, सा तु त्यक्तुमेव न शक्यते। तथापि समाधिमिच्छता पुरुषेण, योगिना पुरुषेण अथवा योगमिच्छता पुरुषेण साधकेन अविद्यानिवृत्तये प्रयासः करणीयः एव। यावत्पर्यन्तं शरीरं भवति तावत्पर्यन्तम् अविद्या अथवा अविद्यावासना तु भवत्येव। कदाचित् अविद्या न स्यात्, परन्तु अविद्यायाः वासना तु भवत्येव। शरीरम् अविद्यावासनाम् अन्तरा, अविद्यावासनां विना शरीरं शरीरव्यापारश्च नैव प्रवर्तते। तस्मात् योगिनः अपि सशरीरस्य अविद्या वा अविद्यावासना वा भवति एव। तथापि अविद्यानिवृत्तये तेन प्रयासः करणीयः एव, अन्यथा योगः न सेत्स्यति। तस्मात् योगमिच्छता पुरुषेण अथवा योगस्य योगिना पुरुषेण वा अविद्यानिवृत्तिः अनिवार्यतया स्वीकर्तव्या भवति। तदर्थम् अविद्यानिवृत्तये किं करणीयमिति इदानीं विचारः भवति, अविद्यानिवृत्तिसाधनानि कानि सन्ति इति विचारः भवति। तस्मात् तत्र कोऽपि क्लेशः नास्ति इति मन्ये। इदानीं यथा उदाहरणम्, अस्माकं जीविकार्थं वृत्ति धनार्थं वृत्तिरपेक्षते, वृत्त्यर्थं अपरविद्या अपेक्षते, लोकविद्याः अपेक्षन्ते, कौशलम् अपेक्षते, स्किल् अण्ड् एजुकेशन् सर्टिफिकेशन्, एतत् सर्वं किमर्थम् अपेक्षते? वृत्त्यर्थम्। एवञ्च एतत् सर्वं प्राप्य वृत्तिं प्राप्नोति, वृत्तिं प्राप्य धनं प्राप्नोति, धनं प्राप्य लोक जीवनं करोति। एवञ्च लोकजीवनाय धनम् अपेक्षते, परन्तु यः एकान्ते सुखम् अनुभवितुम् इच्छति, यः तु सन्यासं स्वीकर्तुम् इच्छति, तेन तु प्रथमं धनत्यागः करणीयः। नैव कथं धनं त्यक्त्वा कथं जीवति इत्युक्ते नास्ति, धनम् अत्यक्त्वा सः सन्यासी भवितुमेव अर्हति। सन्यासमिच्छता पुरुषेण अवश्यं धनं यथा त्यक्तव्यं, तथा योगमिच्छता पुरुषेण अविद्या त्यक्तव्या एव। यथा धनं लोकजीवनाय लौकिकजीवनाय अपेक्षते, तथा अविद्यापि लोकयात्रायै अपेक्षते, योगार्थं तद् नापेक्षते। यथा सन्यासाय धनं नापेक्षते, एकान्ताय धनं नापेक्षते, तथा योगार्थं समाध्यर्थं शान्त्यर्थं अविद्या नापेक्षते, अविद्यानिवृत्तिरेव अपेक्षिता। तदर्थम् अविद्यानिवृत्तिवृत्त्यर्थम् अयं प्रयासः एव इति अस्माभिः तत्र योगसूत्रकारेण दर्शितम्।
एतत् भवन्तः एतत् चिन्तयन्तु, अन्यदेकं पुनः कथयामि अहम्, एतत् अवश्यं वक्तव्यं भवति. शास्त्राणि विधिं वा निषेधं वा न कु निषेधौ शास्त्रेषु परिदृश्यमान डूस् एण्ड् डोण्ट्स् एतत् करणीयम् अविद्या त्याज्य इति आदेशः नैव क्रियते. अविद्या त्यक्तव्या इति आदेशेनापि विधिनापि अविद्या त्यक्तुं न शक्यते. अविद्या न आश्रयणीया इत्येतावता अविद्यायाः अविद्या उपासनं त्यक्तुं न शक्यते. अतः विधिनिषेधेन शास्त्राणां प्रवृत्तिर्न भवति. डूस् एण्ड् डोण्ट्स् इति शास्त्राणां परमं लक्ष्यं नास्ति. शास्त्रस्य किं स्वरूपम् इत्युक्ते, शास्त्रम् एवमिच्छति चेत् एतादृशस्य फलस्य साधनम् एतद् भवति इत्येव कथयति. अर्थात् योगस्य योगरूपस्य फलस्य कृते अविद्यानिवृत्तिः कारणम् इत्येतावन् उक्तम्. मोक्षस्य अविद्यानिवृत्तिः कारणम् अथवा अविद्याप्रतिबन्धिका, मोक्षस्य अविद्याप्रतिबन्धिका, योगस्य अविद्याप्रतिबन्धिका, योगस्य क्लेशाः प्रतिबन्धकाः इत्येवं प्रतिबद्धप्रतिबन्धकभावः कार्यकारणभावयोः उक्तः. इदानीं यः योगमिच्छति तेन किं कार्यमिति तेन स्वीकर्तव्यम्. तस्मात् शास्त्रकारेण योगिना किं कर्तव्यमिति न उपदिश्यते, योगिनः किम् अनुकूलमिति उपदिश्यते, उपदेशमात्रं न तु आदेशः. तस्मात् वेदर् यु वाण्ट् इट् आर् नाट्, वेदर् यु वेल्कम् आर् नाट्, वाट् एवर् हेपन्स् हेपन्स्, परन्तु मया किं कार्यमिति मया निर्धारणीयम्. अत एव स्वर्गमिच्छता पुरुषेण ज्योतिष्टोमयागः विहितः. ज्योतिष्टोमयागः विहितः इत्युक्ते अवश्यं कर्तव्यमिति नार्थः. स्वर्गमिच्छति चेत् कुरु. स्वर्गेच्छायाः ज्योतिष्टोमयागस्य च मध्ये कश्चन सम्बन्धः अस्ति. स्वर्गस्य ज्योतिष्टोमयागस्य च मध्ये कार्यकारणभावरूपसम्बन्धः वर्तते इत्येव उक्तम्. यदि भवान् इच्छति तर्हि कुरु, यदि नेच्छति तर्हि त्यज. तस्मात् भवता किं कार्यमिति शास्त्रेण नोच्यते. योगशास्त्रकारेण भवता अवश्यम् अविद्या त्यक्तव्या इति नोच्यते. योगमिच्छति चेत् एतद् अवश्यं कर्तव्यं भवति इति सः कार्यकारणभावसम्बन्धमात्रं दर्शयति इति भवद्भिः एतत् चिन्तनीयम्. एवं राग इस् इन्वर्स्लि प्रपोर्शनल् टु द्वेष. Both these properties reside in us independently. Evam dveshara raga dveshayoho svatantrena avastha vartate tathapi vishe visheshe ragah abhivruddhasche tatra dvesho na bhavati, dveshah abhivruddhasche ragav na bhavati. Etattu drishtam asmati. Arthat ekasya kleshasya संवर्धनेन अन्यस्य अभिभवः भवत्येव, तावदेव उक्तं. न तु द्वयो एकः भवति चेत् अपरं न भवति इति नोक्तम्. यथा अस्माकं क्षेत्रेषु काङ्ग्रेस् वृक्षाः यदि वर्धन्ते तर्हि अस्माभिः उक्तानि बीजानि सर्वाणि नश्यन्ति. नश्यन्ति इत्युक्ते न भवन्ति इत्यर्थः. तत्तेषाम् अङ्कुराः नैव दृश्यन्ते इत्यर्थः. तस्मात् काङ्ग्रेस् वृक्षाणां छेदनं करणीयमेव, न क्रियते क्षेत्रं नष्टं भवति. तस्य अर्थः कः? एकस्य अभिवृद्धिः भवति चेत् अपरं स्वयं तत्र कार्यं न करोति इत्यर्थः. एवञ्च रागः कार्यं करोति चेत् द्वेषः कार्यं न करोति. द्वेषः कार्यं करोति एकस्मिन् वस्तुविशेषे. यः आम्रफलम् इच्छति सः आम्रफले द्वेषं न करोति. यः आम्रफले द्वेषं करोति सः आम्रफलं नेच्छति. तावदेव. तस्य अर्थः उभयोः असत्त्वमिति न अर्थः, परन्तु एकस्य प्रभावः अधिकः भवति चेत् अपरस्य अभिभवः इत्यर्थः. भवतः समाधानमेव उक्तम्. ओन्ली इफ् बोत् आर् एम्ड् एट् द सेम् पर्सन् आब्जेक्ट् verifying the proportion should be relevant. Tadeva shastrakarana api uktam. Asmita vishaya adya vayam charchaam karishyamah. Asmitayaha lakshanam vayam pashyamah.
तद्विषये अहं कथयामि. अभिनिवेशविषयेपि अद्य अस्माभिः विशिष्य उच्यते. अस्मात् नारायणन् महोदयस्य एते प्रश्नाः सामान्यतः अत्र समाहिताः भवन्ति. तदग्रे पुनः कक्षायाः अन्ते पुनः यदि भवन्तः चर्चाम् इच्छन्ति चेत् वयं कर्तुं शक्नुमः. तर्हि अहम् अग्रिमविषयं स्वीकरिष्यामि. अधुना तद्विषये भवतां सविधे सर्वेषां सविधे टेक्स्ट् वर्तते वा? वर्तते इति मन्त्रापि अहम् अत्र दर्शयिष्यामि. पूर्वसूत्रे अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाराणाम् इति चतुर्थे सूत्रे अविद्यास्मिता रागद्वेष अभिनिवेशाः इति पञ्चसु क्लेशेषु चतुर्णाम् उत्तरेषाम् अस्मिता रागद्वेषाभिनिवेशानां चतुर्णां क्षेत्रम् अविद्या एवञ्च मूलम् अविद्या इत्युक्तम्. अन्येषां तावत् अविद्यायाः मूले तेषाम् उत्पत्तिः. तस्मात् क्लेशानां वारणाय अस्माभिः प्रत्येकं क्लेशस्य वारणाय महान् श्रमः न कर्तव्यः, अपि तु अविद्यानिवृत्तौ एव प्रयासः करणीयः. अविद्यानिवृत्तौ सर्वेषाम् इतरेषां क्लेशानां स्वयमेव निवृत्तिः इति शास्त्रकारेण तत् अभिप्रेतमुक्तम्. अधुना तत्र अविद्यालक्षणम् अग्रे कथयति. यथा एकैकं क्लेशं स्वीकृत्य सः क्लेशानां लक्षणं विशिष्यलक्षणं निरूपयति. अविद्यालक्षणमाह अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्मख्यातिः अविद्या. व्याकरणसूत्रेषु यथासङ्ख्यमनुदेशसमानाः इति व्याकरणसूत्रं किञ्चिदस्ति. तत्र एचो यवायवः इति सूत्रम् उदाहरणम्. एचः अयवायावः, भवन्तः व्याकरणस्य परिचयः येषाम् अस्ति ते जानन्ति. एतेषां क्रमशः एचः ए ऐ ओ औ इति चतुर्णां वर्णानां क्रमशः अचिवर्णे परे ऐ अव् आय् आव् इति चत्वारः आदेशाः सम्भवन्ति इति सूत्रकारः निरूपयति. तत्र क्रमशः स्वीकर्तव्यम्. एकारस्य स्थाने अयादेशः, ओकारस्थाने अवादेशः, औकारस्थाने आवादेशः, ऐकारस्थाने आयादेशः इति क्रमशः तत्र आदेशाः निरूपणीयः. एवञ्च पूर्वमपि एचः इति क्रमः कश्चित् दर्शितः, तेनैव क्रमेण अय अय ऐ अव् आय् आव् इति आदेशाः अपि प्रकीर्तिताः सन्ति. तथैव अत्रापि अस्मिन् सूत्रे अनित्य अशुचि दुःख अनात्मसु नित्यशुचि सुख आत्मख्यातिरविद्या यथाक्रमम् अन्वयः करणीयः. यथाक्रमान्वयः नाम अनित्ये नित्यम्, अशुचौ शुचिरिति, दुःखे सुखमिति, अनात्मनि आत्मेति ख्यातिः. ख्यातिर्नाम ज्ञानम्, ज्ञानं नाम ग्रहणम्. अर्थात् अनित्यं यद्वस्तु अस्ति तत् नित्यमिति तस्य ग्रहणम्, अनित्ये वस्तूनि नित्यत्वग्रहणम्. अशुचौ अशुचिभूते वस्तूनि, अर्थात् अशुद्धे वस्तूनि, यः शुचिर्नास्ति तादृशे वस्तूनि अशुचौ शुचिः इति ग्रहणम्, अर्थात् शुद्धं पावनम् इति शुचित्वग्रहणम्. दुःखे दुःखात्मके वस्तूनि सुखं सुखात्मकत्वव्यवहारः. अनन्तरम् अनात्मनि शरीरे आत्मा इति क्रमः, आत्मा इति ग्रहणम्. एवं क्रमेण अनित्य अशुचि दुःखानात्मसु अनित्यम् अशुचि दुःखम् अनात्मा च इत्येतत् सर्वम् अनित्याशुचि दुःखानात्मानः तेषु अनित्याशुचि दुःखानात्मसु कीदृशख्यातिः नित्यं शुचि
सुखम आत्मा इति च ख्याति भ्रमः इत्यर्थः एवञ्च अनित्यं वस्तु नित्यत्वेन गृह्यते अस्माभिः लोके तावत् एकं किञ्चित् वस्तु गृह्णीमः क्रयणार्थं वयं गच्छामः सामान्यतः यदा क्रयणार्थं कस्यचन वस्तुनः क्रयणार्थं गच्छामः तर्हि प्रथमप्रश्नः एतद्वस्तु चिरञ्जीवति वा एतद् वस्तु चिरकालम् आगच्छति वा इति पृच्छामः चिरम् आयाति वा एतद्वस्तु चिरं तिष्ठति वा इति प्रश्नं पृच्छामः एवञ्च यद्वस्तु स्थिरं यद्वस्तु बहुकालं चिरं तिष्ठति तादृशं वस्तु वयं गृह्णीमः परन्तु वस्तु चिरं तिष्ठति इति पूर्वम् एकः कालः आसीत् वयं पृच्छामः स्म एतत् ग्यारण्टि दास्यति वा विक्रयकर्तारं वयं पृच्छामः ग्यारण्टि दास्यति वा सः कथयति हा ग्यारण्टि दास्यामि अहं यदा कदापि एतद्वस्तु किमपि न भवति इति अहं ग्यारण्टि दास्यामि इति कथयन्ति स्म पूर्वं ग्यारण्टि इति पत्रं किञ्चित् आसीत् शनैः शनैः जनैः ज्ञातं किमपि ग्यारण्टि दातुं न शक्यते इति ज्ञातं कस्यापि वस्तुनः ग्यारण्टि दानं न सम्भावितम् इति ज्ञातं तस्मात् कस्यचित् वस्तुनः ग्यारण्टि दानं न शक्यते इति चेत् तदानीं इतः परं वारण्टि इति पृथक् पत्रम् आगतं वारण्टि इत्युक्ते ग्यारण्टि दातुं न शक्यते परन्तु वयं यदा एतद्वस्तु नष्टं भवति तदानीं पुनः अधि आगम्यतां पुनः अन्यदेकं वस्तु दास्यामि अथवा एतस्य वस्तुनः किञ्चित् सम्यक् तस्य पुनर्व्यवस्थापनं कृत्वा दास्यामि इति कथयति अर्थात् इदानीं ग्यारण्टि गतं वारण्टि आगतम् नष्टं चेदपि पुनः भवतां यथा नष्टं न स्यात् तथा करिष्यामि इति वचनं ददाति एवञ्च तादृशवचनमात्रं ददाति तर्हि इदानीं किं ज्ञायते अनेन वस्तु नित्यं नास्ति किमपि वस्तु नित्यं न सम्भवति अपि तु अनित्यम् इति वयं जानीमः तथापि अनित्ये वस्तुनि अस्माकं नित्यत्वभ्रमः तेन भ्रमेणैव वयं व्यवहरामः कोऽपि चिन्तयति वा अद्य गृहीतं वस्तु गृहपर्यन्तम् एतत् नयामि न वा इति कोऽपि न चिन्तयति एतद् गृहीतं वस्तु आपणे क्रीतं वस्तु निरन्तरं मया सह तिष्ठति इति कृत्वा एव गच्छति सम्भ्रमः वर्तते एवञ्च अनित्येषु वस्तुषु अनित्येषु पदार्थेषु नित्यत्वभ्रमः तेनैव भ्रमेण व्यवहारः अन्यथा सः भ्रमः नास्ति चेत् कोऽपि किमपि क्रयविक्रयादिकं कार्यमेव न करोति भयं भवति यथा इदानीं गृहीतं वस्तु गृहपर्यन्तं न तिष्ठति चेत् तत्तद् गृहीत्वा किं प्रयोजनं तस्मात् अनित्येषु नित्यत्वभ्रमेणैव व्यवहारः चलति स भ्रमः नास्ति चेत् व्यवहारः एव न भवति क्रयविक्रयणव्यवहारः एव न भवति एवम् अशुचिषु पदार्थेषु शुचित्वभ्रमः एतावत्पर्यन्तमासीत् इदानीं कोरोना कालेन सर्वं गतं सर्वत्र अशुचित्वप्रमा जाता इदानीम् अस्माकं भ्रमः गतः इदानीम् अस्माकं अशुचिपदार्थेषु शुचित्वभ्रमः गतः इदानीं सर्वेषां मौनं सम्पादयतु किरणमहोदय मध्ये ये केपि वक्तुम् इच्छन्ति वक्तुं शक्नुवन्ति आत्मनः मौनचिह्नं विच्छिद्य भवन्तः अत्र बोधयितुं शक्नुवन्ति परन्तु सामान्यतः भवन्तः मौनिनः भवन्ति तत्र अशुचिषु पदार्थेषु शुचित्वभ्रमः अतैव खलु जनाः वयं सर्वे आहारविक्रयकेन्द्रेषु गत्वा शुचित्वभ्रमेणैव भोजनं कुर्मः तानि सर्वाणि वस्तूनि तत्र अशुचीनि भवन्ति इति ज्ञात्वापि तत्र अशुचिव्यवहारः भवति इति ज्ञात्वापि गृहे यथा शुचित्वं न भवति शुचित्वं शुचित्वं तत्र नास्ति इति ज्ञात्वापि शुचित्वभ्रमेणैव अस्माकं भोजनं प्रवर्तते एवञ्च अशुचिषु पदार्थेषु शुचित्वभ्रमः अपि अस्माकं व्यवहारकारणं भवति एवं
तथैव अना दुःखेषु पदार्थेषु सुखभ्रमः दुःखे सुखभ्रमः इति नास्ति दुःखम् इत्युक्ते दुःखजनकेषु पदार्थेषु सुखजनकत्वबुद्धिः अर्थात् वयं जानीमः विषयपदार्थाः दुःखमपि जनयन्ति इति जानीमः सर्वे विषयपदार्थाः दुःखमपि जनयन्ति यथा उदाहरणं भर्जितं भवति अहं कथयामि बोण्डा इत्यादिकं तत् दुःखमपि जनयन्ति इति सर्वे जानन्ति तथापि दुःखेषु विषयेषु दुःखजनकेषु विषयेषु दुःखसाधनभूतेषु विषयेषु सुखभ्रमः जायते यत् सुखसाधनम् इति ज्ञानमस्ति अन्यथा भोजनं न भवति तेषां तस्मात् दुःखसाधनेषु विषयेषु सुखसाधनत्वाभिमानः अपि दुःखे सुखभ्रमः इति उच्यते अर्थात् वेदनाम् अनुभूय सुखम् अनुभवामि इति नार्थः अपि तु दुःखसाधनेषु विषयेषु सुखसाधनत्वभ्रमः इदं सुखसाधनम् इति भ्रमः दुःखेषु सुखभ्रमः इत्युच्यते अनात्मनि शरीरे शरीरं तावद् अनात्मा वर्तते अनात्मनि शरीरे आत्मभ्रमः अहमेव इदमहमेव इति भ्रमः इदमहमेव इति भ्रमः नास्ति चेत् कोऽपि शरीररक्षणार्थं न प्रवर्तते तस्मात् सः भ्रमः अपेक्षित एव तस्मात् अनात्मनि आत्माभिमानेनैव व्यवहारः चलति एवञ्च एते अभिमानाः अर्थात् एतादृशी ख्यातिः एव एतादृशः प्रतिभासः एव अविद्या इत्युच्यते एतादृशः भ्रमः एव अविद्या इत्युच्यते एवञ्च अनित्ये वस्तुनि नित्यत्वभ्रमः अशुचौ वस्तुनि शुचित्वभ्रमः दुःखात्मके वस्तुनि सुखत्वभ्रमः अनात्मनि शरीरे आत्मभ्रमः इत्येवं क्रमेण या ख्यातिः अस्ति सा ख्यातिः अविद्या अद्य केनापि अत्र प्रश्नः क्रियते वा अनात्मनि इति कथम् प्रश्नः अनात्मनि इति कथमिति किम् अनात्मनि खलु अनात्मनि इत्युक्ते आत्मभिन्ने वस्तुनि इत्यर्थः यद् आत्मा न भवति तस्मिन् अनात्मनि आत्मा शरीरं तावद् आत्मा न भवति अर्थात् शरीरम् आत्मभिन्नं वस्तु अनात्मनि शरीरे आत्मा इति भ्रमः अनात्मनि आत्मभ्रमः इत्यर्थः तत्र प्रश्नः अस्ति अवगतम् एतावदेव मया एतेन अपुण्ये पुण्यभ्रमः अनर्थे अर्थभ्रमः लोके तावत् अन्ये भ्रमाः अपि सन्ति परन्तु सर्वेषां भ्रमाणाम् अस्मिन्नेव अन्तर्भावः सर्वेपि प्रतिभासाः एतादृशाः भ्रमः अत्रैव अन्तर्गच्छन्ति तत्र एतेन पुण्ये अपुण्ये पुण्यभ्रमः अनर्थे अर्थभ्रमः व्याख्यातः इत्युक्तं व्याख्यातः इत्युक्ते एतत् सर्वमपि अत्रैव अन्तर्गच्छति इत्यर्थः एतादृशानां सर्वेषां भ्रमाणां योजनम् अत्र सूत्रे कर्तुं न शक्यते अत्र एतेषु एव भ्रमेषु सर्वेषाम् अन्तर्भावस्सम्भवति यथा अपुण्ये पुण्यभ्रमः अपुण्ये नाम अशुभे वस्तुनि शुभत्वबुद्धिः तत् अशुचौ शुचिभ्रमः तत्रैव अन्तर्गच्छति अनर्थे अर्थभ्रमः यदनर्थकारी भवति तस्मिन् अर्थकारी यत् इति भ्रमः जायते अस्माकं यथा एषु दिनेषु तत्र किमुच्यते अत्र एतादृशम् अर्थम् अत्र योजय तेन विंशतिवर्षानन्तरम् एतावान् अर्थः भवतः उपलभ्यते इति कथयन्ति तत्र अनर्थे अर्थभ्रमः तत् तत् भवति वा न वा इति कोऽपि न जानाति परन्तु कदाचित् तत्र व्याजेन कश्चित् प्रतारयत्यपि प्रतारणं करोत्यपि तस्मात् अनर्थे अर्थहीने अथवा अर्थविपरीतार्थदायके वस्तुनि अर्थभ्रमः अपि अस्ति खलु प्रयोजनं भवति इति भ्रमः अस्ति खलु सोऽपि भ्रमः दुःखे सुखभ्रमवत् दुःखे सुखभ्रमवत् दुःखसाधने वस्तुनि सुखसाधनत्वभ्रमः यथा तथा अर्थसाधने अनर्थसाधने वस्तुनि अर्थसाधनत्वभ्रमः इति
तत्रैव अन्तर्गच्छति. तस्मात् एते चत्वारः ये भ्रमाः अभिमानविशेषाः उक्ताः एषैव अविद्या भवति. एवम् एवम् एतादृशाः भ्रमाः लोके सहस्रशः लक्षशः सन्ति, परन्तु सर्वे भ्रमाः अत्रैव अन्तर्गच्छन्ति, अस्मिन्नेव अन्तर्गच्छन्ति, एषा अविद्या भवति. अर्थात् अत एव सूत्रकारेण उक्तं, व्याख्याकारेण उक्तम् इति अविद्यायाः सामान्यलक्षणम्. अतस्मिन् यत् तन्न भवति तदिति तत्र भ्रमः. यथा अजले जलभ्रमः, एवम् एवमेव यथा अस्माकं नाट्यादिषु रङ्गमञ्चे अग्निं तद्दाहं तस्य धूमञ्च दर्शयन्ति, परन्तु रङ्गमञ्चे अग्निरेव न भवति, केवलम् अग्निप्रतिभासः भवति. तत्र दीपयोजनेन, दीपसंयोजनेन, रक्तवर्णसंयोजनेन च अग्निं दर्शयन्ति. एवञ्च अग्निभ्रमः तत्र जायते, अनग्नौ अग्निभ्रमः जायते. तथा अस्माकम् एवं लोके अतस्मिन् यत् अनग्निः अग्निर्न भवति अतस्मिन् तत् प्रतिभासः, अग्निप्रतिभासः यथा नाट्यादिषु अनुभूयते, तथैव एते भ्रमाः सर्वे अभिमानविशेषाः एव अविद्या इत्युच्यते. अतस्मिन् तत् प्रतिभासः अविद्या इति अविद्यायाः सामान्यलक्षणं. तस्याः एव भेदप्रतिपादनम्. अविद्यायाः कथं भेदाः भवन्ति इत्युक्ते एते भेदाः उक्ताः. अनित्येषु घटादिषु नित्यत्वाभिमानः अविद्या इत्युच्यते. अनित्येषु घटादिषु, घटादयः पदार्थाः अनित्यः, वाच् कार् अनित्यः पदार्थः. अनित्येषु घटादिषु नित्यत्वाभिमानः, एतत् नित्यम्, एतत् बहुकालं चिरं जीवति, लैफ् टैम् वारण्टि इत्युच्यते. लैफ् टैम् कस्य कार्यानस्य, अस्माकं जायते. कार्यानस्य लैफ् इत्युक्ते द्वितीयदिने तत् नष्टं चेत् जातं, तत् नष्टमेव. तस्मात् अनित्येषु पदार्थेषु नित्यत्व अभिमानमात्रम् अविद्या इत्युच्यते. एवम् अशुचिषु कायादिषु, अशुचिषु कायादिषु शुचित्वाभिमानः, शुचित्याभिमानः, शुचित्वाभिमानः इति पठनीयं. पश्यन्तु अत्र कोऽपि विशेषः अस्ति. कालेन प्रथमः विकल्पः कालस्य विकल्पः, एवञ्च यद्वस्तु कालतः, यस्य वस्तुनः कालसीमा अस्ति, यस्य वस्तुनः कालपरिच्छेदः अस्ति, तद्वस्तु अनित्यं भवति. यस्य वस्तुनः देशसीमा भवति, यस्य वस्तुनः देशसीमा भवति, तद्वस्तु अशुचिर्भवति. यस्य वस्तुनः गुणसीमा भवति, तद्वस्तु दुःखं दुःखम् उत्पादयति. एतत् किञ्चित् सावधानैः भवति श्रोतव्यम्. अनित्यमिति किमुच्यते? कालस्य व्यवच्छेदः, कालेन यद्वस्तु नष्टं भवति तद् अनित्यं भवति. कालः तत्र कारणम्, अद्य भवति श्वः न भवति, तस्मात् तद् अनित्यम्. तस्मात् कालपरिच्छेदः यस्य वस्तुनः भवति तद्वस्तु अनित्यम् इत्युच्यते. अर्थात् अनित्ये वस्तुनि नित्यत्वभ्रमः अस्माकं जायते. कालतः परिच्छिन्ने वस्तुनि कालतः अपरिच्छिन्नमिदम् इति, कालतः अपरिच्छिन्नमिदमिति अस्माकं भावः जायते. तत् एका अविद्या, कालग्रहणपूर्वक अविद्या सा. ये कालं सम्यक् न गृह्णीमः, अत एव अविद्या. द्वितीयं यदस्ति, देशग्रहणम् अस्माकं सम्यक् नास्ति. अशुचिः शुचिः इति कथं ज्ञायते? यद्वस्तु सर्वदेशान् व्याप्य तिष्ठति तद्वस्तु शुचिर्भवति. पश्यन्तु आकाशः, आकाशः सर्वत्र व्याप्तः, शुचिर्भवति. वायुः सर्वत्र व्याप्तः, शुचिर्भवति. सूर्यस्य किरणादिकं सर्वत्र, दीपः सर्वत्र व्याप्तः, शुचिर्भवति. यद्वस्तु देशतः परिच्छिन्नं भवति तद् अशुचिर्भवति. कस्
देशे तिष्ठति अशुचिर्भवति यथा जलं सर्वत्र प्रसरति शुचिर्भवति एकत्र तिष्ठति अशुचिर्भवति यद्यद् वस्तु देशतः परिच्छेदं प्राप्नोति तद्वस्तु अशुचिर्भवति तत्र शुचित्व भ्रमः जायते अस्माकं कालतः परिच्छिन्नं वस्तु कालतः अपरिच्छिन्नम् इति चिन्तयामः अतः देशतः अपरिच्छिन्नं वस्तु देशतः परिच्छिन्नं वस्तु देशतः अपरिच्छिन्नम् इति चिन्तयामः अतः तत्र शुचित्व भ्रमो जायते यतः एकं देशः का देश देश कालप्रज्ञा सम्यक् नास्ति देशप्रज्ञा सम्यक् नास्ति अस्माकं अत एव भ्रमः तृतीयं यद्वस्तु गुणतः सर्वदा परिच्छिन्नम् अपरिच्छिन्नं भवति तद्वस्तु सुखं जनयति यद्वस्तु गुणतः परिच्छिन्नं भवति तद् दुःखं जनयति तत् अस्माकम् उच्यते खलु क्वालिटि नास्ति चेत् दुःखं जायते क्वालिटि अस्ति दुःखं न भवति यदा किञ्चित् आम्रफलं एक्स्पोर्ट् क्वालिटि इति लिखन्ति एक्स्पोर्ट् क्वालिटि क्वालिटि इति उच्यते चेत् तत् सुखं जनयति यद्वस्तु साधारणम् इत्युच्यते तत् दुःखं जनयति तद्वस्तु तादृशं सुखं न जनयति तस्मात् दुःखमिति कथं गुणतः परिच्छिन्नं भवति चेत् दुःखं जनयति गुणतः अपरिच्छिन्नं भवति चेत् सुखं जनयति तस्मात् तद्दृष्ट्यापि अस्माभिः दुःखे सुखभ्रमः जायते गुणकारणतः चतुर्थं तावत् चैतन्यजडविषयकं यत् चित् भवति तद् आत्मा भवति यत् छिन्न भवति यत्र यस्मिन् चैतन्यं नास्ति तत् अनात्मा भवति अनात्मनि अचिन्मये वस्तुनि चिद्भ्रमः अस्माकं जायते एतत् शरीरमस्ति खलु शरीरं जडं परन्तु शरीरं जडमिति न भाति एतत् चिन्मयमिति वयं चिन्तयामः शरीरे चिन्मयत्वभ्रमेणैव आत्मभ्रमः अस्माकं तस्मात् अचिति चिद्भ्रमः एवञ्च किं जातं कालतः अपरिच्छिन्ने परिच्छिन्ने वस्तुनि काल अपरिच्छेदभ्रमः देशतः परिच्छिन्ने वस्तुनि देशापरिच्छेदभ्रमः गुणतः अपरिच्छिन् परिच्छिन्ने वस्तुनि गुण अपरिच्छेदभ्रमः अचितिपदार्थे चित्पदार्थभ्रमः एवं भ्रमः यः जायते एवम् अभिमानः एष एव अविद्या अविद्याशब्देन उच्यते एतादृश क्रैटीरिया एतत् चत्वारि त्यक्त्वा अन्यत् किं सर्वम् अत्रैव अन्तर्गच्छति तस्मात् अन्यत् सर्वम् अत्रैव अन्तर्गच्छति एतद्विषयम् एतत् चत्वारि त्यक्त्वा अन्यः कोऽपि आयामः एव नास्ति तस्मात् चतुर्विधः क्रमः अत्र दर्शितः शास्त्रकारेण एवञ्च अशुचिषु कायादिषु चित्ताभिमानः दुःखेषु विषयेषु सुखाभिमानः अनात्मशरीरे आत्माभिमानः एतेन अपुण्यपुण्यभ्रमः अनर्थनर्थभ्रमः इत्यादिकं सर्वमपि व्याख्यातम् इति सूत्रकारेण उक्तम् एवञ्च इदानीं वयं केनचित् लिखितं नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्तनयोस्तत्त्वदर्शिभिः इति सिमिलर् अहम् एतत् सम्यक् नावगच्छामि एतत् सिमिलर् इति कथम् एतत् सर्व एतत् एतस्य तस्य च साम्यम् अस्ति इति मनसि तत् व्याख्यानं नायाति तस्मात् तस्य उत्तरं न यच्छामि अहम् एतावत् कथयामि यत् भगवद्गीतायामपि यत् यदुक्तम् अभिमानविषये यथा मात्रा स्पर्शास्तु कौन्तय्य शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तांस्थितक्षस्व भारत प्रज्ञावादाश्च भाषसे इत्यादिषु भगवता श्रीकृष्णेन अभिमानकारणेनैव अतत्वे तत्त्वभ्रमेणैव भवता एतत् सर्वम् अनुभूयते दुःखादिकम् अतः तत्त्वं अतत्वे तत्त्वभ्रमं परित्यज इति कृष्णेन भगवता यथा उपदिष्टं तत्रापि अविद्याय उपदिष्टः परन्तु नासतो विद्यते भावो नाभावो विद्यतः इत्यत्रापि अविद्याय उपदिष्टा इति अहं न जानामि अतः तद्विषये अहं विवरणम् अधुना नैव गच्छामि अहम् अग्रे एतद्विषये एवञ्च इदानीम् अविद्यायाः लक्षणमुक्तम् अस्मितां लक्षयति अर्थात् अस्मितायाः लक्षणं कथयति दृग्दर्शनशक्त्योः एकात्मता
ಇವ ಅಸ್ಮಿತ ಏಕಾತ್ಮತೆಯವ ಅಸ್ಮಿತ ಏಕಾತ್ಮತೈವ ಅಸ್ಮಿತ ದುರ್ದರ್ಶನ ಶಕ್ತಿಯೋ ಏಕಾತ್ಮತೈವ ಅಸ್ಮಿತ ಅಸ್ಮಿತ ನಾಮ ಅಹಮಸ್ಮಿ ಅಹಂ ಅಸ್ಮಿ ಇತಿ ಬುದ್ಧಿ ಅಸ್ಮಿತ ಅಹಮಸ್ಮೀತಿ ಕಥಂ ಅಹಂ ಅಸ್ಮೀತಿ ಅನಯೋ ಐ ಸ್ಪಷ್ಟ ಶೃಣ್ವಂತು ಅಹಮಸ್ಮೀತಿ ಬುದ್ಧಿ ಅಸ್ಮಿತ ಯದಿ ಅಹಮಸ್ಮೀತಿ ಬುದ್ಧಿ ಕಸಚಿತ್ ನಭವತಿ ಚೇತ್ ಅಸ್ಮಿತ ನಾಸ್ತಿ ಅರ್ಥ ತತ್ರ ಅಹಂ ಅಸ್ಮೀತಿ ಯದ್ವಯಮಸ್ತಿ ತದ್ವಯಂ ಏಕಂ ನ ತದ್ವಯಂ ಭಿನ್ನಂ ಕಥಂ ಭಿನ್ನಂ ಇತ್ಯತ್ರ ಶಾಸ್ತ್ರಕಾರೇಣ ಉಚ್ಯತೆ ದೃಕ್ ದರ್ಶನ ಶಕ್ತಿಯೋ ಏಕಾ ದೃಕ್ ಶಕ್ತಿ ಅಪರ ದರ್ಶನ ಶಕ್ತಿ ದೃಕ್ ಶಕ್ತಿರ್ನಾಮ ಪುರುಷ ದರ್ಶನ ಶಕ್ತಿರ್ನಾಮ ಅಂತಃಕರಣಸ್ಯೈವ ಅಹಂ ಭಾವ ಅಂತಃಕರಣ ರೂಪ ಸಾತ್ವಿಕ ಪರಿಣಾಮ ರಜಸ್ತಮೋತ್ತಮೋಭ್ಯಾಂ ಅನಭಿಭೂತ ಬುದ್ಧೇ ಸಾತ್ವಿಕ ಪರಿಣಾಮ ಅಂತಃಕರಣ ರೂಪ ಯಾವ ಉಚ್ಯತೆ ಸೈವ ದರ್ಶನ ಶಕ್ತಿ ಇತ್ಯುಚ್ಯತೆ ಅಂದ್ರೆ ಯಥಾ ಪ್ರಕೃತಿ ಪ್ರಕೃತೇ ಮಹತ್ತತ್ವಂ ಮಹತ್ತತ್ವಸ್ಯೈವ ಅಂತಃಕರಣ ಇತಿ ನಾಮ ಬುದ್ಧಿತತ್ವ ಇತ್ಯುಚ್ಯತೆ ತದೇವ ಅಗ್ರೆ ಭೂತ್ವಾ ಅಂತಃಕರಣ ರೂಪಂ ಪ್ರಾಪ್ನೋತಿ ತಸ್ಮಾತ್ ತತ್ರ ಅಗ್ರೆ ಕಥಂ ಭವತಿ ಮಹತ್ತತ್ವಾದ್ ಅಹಂಕಾರ ಅಹಂಕಾರಾತ್ ಮನಸಃ ಜನನ ತಸ್ಮಾತ್ ಮನಸಃ ಉತ್ಪತ್ತಿ ಕಾಲೇ ಮನಸೇ ಅಂತಃಕರಣಂ ಇತಿ ಭಾಗಃ ತತ್ರ ಸಾತ್ವಿಕ ಪರಿಣಾಮಃ ಭವತಿ ರಜಸ್ತಮೋ ತಮೋ ತಮೋಭ್ಯಾಂ ಕಿಂಚಿತ್ ಅನಭಿಭೂತಃ ಅವಯವಃ ಪರಿಣಾಮ ವಿಶೇಷಃ ಸಹ ಭವತಿ ತತ್ ಜ್ಞಾನಂ ಯಥಾ ಅಸ್ಮಾಕಂ ಮನಸಿ ಜ್ಞಾನಂ ಜಾಯತೆ ತತ್ ಜ್ಞಾನಂ ಸರ್ವಮಪಿ ಅಂತಃಕರಣ ಪರಿಣಾಮ ರೂಪಂ ತತ್ ಯಥಾ ಅಯಂ ಘಟಃ ಇತ್ಯನುಭೂಯತೆ ಅಸ್ಮಾಕಂ ಲೋಕೆ ಯಥಾ ವಯಂ ಚಕ್ಷುಃ ನಿಮೀಲಯಾಮಃ ಚಕ್ಷುಃ ವಿಸ್ತಾರಯಾಮಃ ತದಾನೀಂ ಪುರತಃ ವಿದ್ಯಮಾನಂ ವಸ್ತು ಪಶ್ಯಾಮಃ ಅಯಂ ಘಟಃ ಅಯಂ ಪಟಃ ಇದಂ ಕಂಪ್ಯೂಟರ್ ಯಂತ್ರಂ ಇಯಂ ಲೇಖನಿ ಇದಂ ಇದಂ ಕಿಂಚಿತ್ ಅಯಂ ಬಾಲಃ ಇಯಂ ಬಾಲ ಇದಂ ವಿಮಾನಂ ಇತ್ಯಾದಿ ಇದಂ ಏವಂ ಇತ್ಯಾದಿಷು ಪದಾರ್ಥೇಷು ಯದ್ ಜ್ಞಾನಂ ಜಾಯತೆ ತಜ್ಞಾನಂ ಅಂತಃಕರಣ ಪರಿಣಾಮರೂಪಂ ಜ್ಞಾನಂ ಭವತಿ ತಜ್ಞಾನಂ ತಜ್ಞಾನಸ್ಯ ಮೂಲಭೂತಂ ತತ್ವಂ ಯದಸ್ಯ ಅಂತಃಕರಣಂ ತತ್ ದರ್ಶನ ಶಕ್ತಿ ಇತ್ಯುಚ್ಯತೆ ತದೇ ವಸ್ತುತಃ ಅಹಂ ಅಹಂಕಾರಣ ನಿಷ್ಪನ್ನಂ ಖಲು ತತ್ ಅಹಂಕಾರಣ ನಿಷ್ಪನ್ನತ್ವಾತ್ ತದಹಂ ಇತ್ಯುಚ್ಯತೆ ಅಸ್ಮೀತಿ ಯಃ ಭಾವಃ ಅಸ್ತಿ ಖಲು ಅಸ್ಮೀತಿ ಎದೃಶ್ಯತೆ ತತ್ ಜ್ಞಾನಂ ನಾಸ್ತಿ ತತ್ ತದ್ ಭಿನ್ನಂ ದೃಕ್ಸ್ವರೂಪಂ ತತ್ ಅರ್ಥಾತ್ ಆತ್ಮಭೂತಂ ದೃಕ್ಸ್ವರೂಪಂ ಕಿಂಚಿದಸ್ತಿ ತತ್ ದೃಕ್ಶಕ್ತಿ ಇತ್ಯುಚ್ಯತೆ ಪುರುಷಾಂಶ ಏವಂ ತತ್ರ ಅಂಶದ್ವಯಂ ಶರೀರೇ ವರ್ತತೆ ಏಕಃ ಪುರುಷರೂಪಃ ಅರ್ಥಾತ್ ಅಸ್ಮಿ ಇತಿ ಭಾವಃ ಯಃ ಪಶ್ಯತಿ ಕೇವಲಂ ದ್ರಷ್ಟ ದೃಕ್ಶಕ್ತಿ ರೂಪಃ ಪುರುಷಃ ಸಹ ದ್ರಷ್ಟ ಇತ್ಯುಚ್ಯತೆ ತಸ್ಯ ಯದ್ ದ್ರಷ್ಟೃತ್ವಮಸ್ತಿ ತದ್ ದೃಕ್ಶಕ್ತಿರುಚ್ಯತೆ ತದೇವ ಅಸ್ಮಿತಾಭಾವೇನ ಅಸ್ಮಿ ಇತಿ ತಸ್ಯ ಪ್ರತೀತಿ ಪರಂತು ಅಹಮಿತಿ ಪ್ರತೀತಿ ಮನಸಃ ಅಂತಃಕರಣಸ್ಯ ಯಥಾ ಅಹಂ ಅಹಂಕಾರೇಣ ಉತ್ಪನ್ನತ್ವ ತದ್ ಅಹಮಿತಿ ಪ್ರತೀಯತೆ ಏವಂಚ ಅಹಮಿತಿ ಪ್ರತೀಯಮಾನಂ ಅಂತಃಕರಣ ಪರಿಣಾಮ ರೂಪ ಅಂತಃಕರಣ ಪರಿಣಾಮ ರೂಪ ಅಭಿಮಾನ ಅಹಮಿತಿ ಪ್ರತೀಯತೆ ದೃಷ್ಟೃ ಪ್ರತೀತಿ ಅಸ್ಮೀತಿ ಪ್ರತೀಯತೆ ಅಹಂ ಇತಿ ಚ ಅಸ್ಮಿ ಇತಿ ಚ ಶಕ್ತಿದ್ವಯಂ ಭವತಿ ಪೃಥಕ್ ಶಕ್ತಿದ್ವಯಂ ತಯೋ ಭೇದ ಅಸ್ತಿ ಏಕಾ ದೃಕ್ಶಕ್ತಿ ಅಪರಾ ದರ್ಶನ ಶಕ್ತಿ ಅನಯೋರ್ ಮಧ್ಯೆ ಭೇದಂ ಅಜ್ಞಾತ್ವ ಏಕಾತ್ಮತಾ ದೃಷ್ಟಿ ಯಾ ಜಾಯತೆ ಏಕಾತ್ಮತಾ ಖ್ಯಾತಿ ಯಾ ಜಾಯತೆ ಏಕಾತ್ಮತಾ ಪ್ರತಿಭಾಸ ಯಾ ಜಾಯತೆ ಸೈವ ಅಸ್ಮಿತ ಇತಿ ಕೋಪಿ ಅಹಂ ಅಸ್ಮೀತಿ ನ ಜಾನಾತಿ
सः लोके कदापि कुत्रापि न व्यवहरति. लोकव्यवहारार्थम् अहमस्मि इति ज्ञानम् आवश्यकं. यस्य अहमस्मि इति प्रतीतिर्नास्ति सः भ्रमः नास्ति, अभिमानः नास्ति, सः कुत्रापि न प्रवर्तते. अत एव यः योगी भवति सः अहम् इति त्यजति, सः अस्मि इति जानाति तावदेव. सः अहमस्मि इति न जानाति, सः केवलम् अस्मि इति जानाति. अत एव तस्य अहङ्कारात् तस्य विमुक्तिर्जायते, दूरं गच्छति सः. यस्य दर्शनशक्तिः अनयोः भोक्तृभोग्यत्वेन जडाजडत्वेन अत्यन्तभिन्नरूपयोः एवञ्च अस्मीति यद्दृश्यते दृक्शक्तिः पुरुषः, सः दृक्शक्तिः अजडः. अहमिति अन्तःकरणपरिणामरूपः यः दृश्यते सः जडः. एवञ्च एकं जडम् अपरम् अजडम्. एकं भोक्तृ द्रष्टा यः अस्ति सः भोक्तापि पुरुषः, अपरं भोग्यम् अर्थात् अन्तःकरणमनःपरिणामरूपं वृत्तिरूपं यद् ज्ञानं तद् भोग्यं भवति. एवञ्च एकं भोक्तृ भोग्यञ्च जडम् अजडन्त इत्येवं क्रमेण अत्यन्तभिन्नरूपयोः एतयोः एकत्वाभिमानः यः अस्ति चेत् स एव अभिमानः अस्मिता इत्युच्यते. एवञ्च तत्र एकः पाठः अस्ति, सः पाठः सम्यक् नास्ति. प्रथमपङ्क्तिः परित्यक्तव्या, द्वितीया पङ्क्तिः पठनीया भवति. यथा प्रकृतिवता प्रकृतिवत् प्रकृतिवता इति तदपि सम्यक् नास्ति. प्रकृतिवत् कर्तृत्वरहितेनापि अहं कर्ताहम् इति मन्यते. पश्यतु, प्रकृतौ कर्तृत्वमस्ति. वस्तुतः प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहम् इति मन्यते इति भगवद्गीतायाः वचनं. प्रकृतेरेव सर्वैः सर्वाणि कर्माणि क्रियन्ते, तस्मात् प्रकृतिः कर्त्री. पुष्करपलाशवत् पुरुषः निर्लेपः. पुरुषः किमपि न करोति, सः केवलं पश्यति. पुरुषः पश्यति, प्रकृतिः करोति. गृहेपि एवमेव खलु, गृहेपि सर्वे पाकादिकं नारी करोति, प्रकृतिः करोति. पुरुषः किं करोति? पश्यति, भुङ्क्ति भुङ्क्ते च, सः किमपि न करोति. तस्मात् प्रकृतिः सर्वदैव कर्त्री भवति. पुरुषः निर्लेपः, निश्चलः, तथापि पश्यति, भुङ्क्ते च, भोजनं करोति. तथैव एवञ्च साङ्ख्यमतेनापि प्रकृतिः कर्तृत्वरहिता. प्रकृतिः प्रकृतौ कर्तृत्वमस्ति, प्रकृतिवत् कर्तृत्वं नास्ति पुरुषे. प्रकृतिकर्तृत्वरहितेनापि पुरुषेण अहं कर्ता इति अभिमानः यथा क्रियते तथा अत्रापि अभिमानविशेषेण अस्मिता जायते. सोऽयम् अस्मिताख्यः विपर्यासः अपि एकः क्लेशः. एवञ्च सोऽहमस्मि इति यः अस्मिताख्यः विपर्यासः सः क्लेशः इति अस्य सूत्रस्य व्याख्यानम्. एवञ्च एतद्वयम् अत्यन्तं कठिनमस्ति इत्यतः अहम् अत्रैव किञ्चिदेव अधिकमस्ति, अधिकं नास्ति, एतत् समापयामि. रागस्य लक्षणमाह. रागः कथम् इत्युक्ते सुखानुशयी रागः. सुखम् अनुशेयते इति सुखानुशयी, अर्थात् सुखं सुखस्य पृष्ठतः गच्छति, सुखम् अनुसृत्य गच्छति. सुखम् अभिलक्ष्य गच्छति, सुखं मृगयित्वा गच्छति, सुखस्य पृष्ठतः गच्छति. तत् सुखानुशयी सः रागः. मनः सुखमन्विष्य गच्छति, तदानीं सुखानुशयी रागः. मनः किमर्थं गच्छति सुखमन्विष्य? रागवशात्. तस्मात् सुखानुशयी रागः. सुखं कीदृशं भवति इत्युक्ते इदम् अनुकूलम्, इदं मे अनुकूलम् इति यत् यः यद् ज्ञानमस्ति तत् सुखम्. सुखं नाम किमपि वृत्तिविशेषः नास्ति, इदं मे अनुकूलम् इति यस्य भासते तत् तत् सुखं भवति तावत्. इदं मे प्रतिकूलम् इति भावः यः अस्ति तदेव दुःखम्. एवञ्च सुखम् इत्युक्ते इदं मे अनुकूलम्
इति भावेन यस्मिन् वस्तुनि प्रवृत्तिः भवति तत्सुखं भवति. तत्सुखम् अन्विष्य यत् यत् प्रयुक्तस्सन् मनादिकं सुखम् अन्विष्य गच्छति तसः रागः, सुखानुषयी रागः. तत्र विवरणं करोति, सुखज्ञस्य सुखानुभूतिपूर्वकः सुखसाधनेषु तृष्णारूपः गर्धः. गर्धः नाम अभिलाषः, गर्धः नाम अभिलाषः, नाम अर्थात् दृढः अभिलाषः. बलात् पुरुषं नयति, पुरुषः इच्छति वा न वा. रागः अस्ति चेत् प्रवर्तते एव, रागः नास्ति चेत् न प्रवर्तते. यथा रोड् रथ्यायां मार्गे कश्चित् रूप्यकाणां एकां एकं सङ्ग्रहं पश्यति, तत् तत् बण्डल् दृष्ट्वा तत्र प्रवर्तते. किमर्थं प्रवर्तते? तस्य अन्यत्र गन्तव्यमस्ति, मार्गे अन्यत्र गच्छन् अस्ति, तस्य लक्ष्यम् अन्यत्र, वेगेन गच्छन् अस्ति, तथापि स्थित्वा तद् गृह्णाति. किमर्थं गृह्णाति? रागवशात् भवति. एवञ्च इच्छति वा न वा, रागः प्रवर्तयति. सुखज्ञस्य सुखानुभूतिपूर्वकः, सुखानुभवः तस्य मनसि अस्ति खलु पूर्वं, तद् मनसि निधाय सुखसाधनेषु धनादिषु तृष्णारूपः, एतद् मम अपेक्षितम्, इदं मे स्यात्. तृष्णा नाम इदं मे स्यात्, इदं मदीयं भवेत्, इदं मदीयं भवेत् इति भावेन अभिलाषेण. गर्थः इत्युक्ते अभिलाषः, दृढः अभिलाषः, सः रागसम्यकः क्लेशः, एषः अपि रागसम्यकः क्लेशः. द्वेषः कः भवति इत्युक्ते दुःखानुषयी, तद्विपरीतः, दुःखानुषयी द्वेषः. एवञ्च दुःखात् निवृत्तिं कामयमानः द्वेषः. अत्र प्रथमे सुखे प्रवृत्तिं सम्पादयति रागः, अत्र दुःखे निवृत्तिं सम्पादयति द्वेषः. दुःख अनुषयी द्वेषः, अर्थात् दुःखं नाम इदं मे प्रतिकूलम् इति भावः. इदं मे प्रतिकूलमिति यस्मिन् वस्तुपदार्थे भावः भवति सः पदार्थः दुःखम् इत्युच्यते. दुःखलक्षणमुक्तम् इति तदर्थमेव उक्तं. तदभिज्ञस्य पुरुषस्य तदनुस्मृतिपूर्वकं तत्स्मरणं जायते तत्साधनेषु, तादृशदुःखसाधनेषु पदार्थेषु अनभिलषितः, अभिलाषा न भवति, दूरं गच्छामि इति चिन्तयति, अभिलाषा न जायते. अनभिलषतः योऽयं निन्दात्मकः क्रोधः, तद्विषये एतत् मास्तु, एतन्मे मा भूत्, एतत् मत्सम्बन्धः एतस्य मा भूत् इति कृत्वा यः क्रोधः जायते स एव द्वेषः. यथा कश्चित् पुरुषः पूर्वम् अस्माभिस्सह कलहं कुर्वाणः, कश्चित् पुरुषः मया मार्गे दृष्टः, तं दृष्ट्वा एतस्य सम्बन्धो मे न स्यात् इति कृत्वा अहं मार्गान्तरम् अन्विष्य गच्छामि, एषः द्वेषः. किमर्थं? तत् तद्दुःखसाधनमिति ज्ञात्वा तद्दुःखसाधने मम विरक्तिः, अर्थात् एतद्दुःखसाधनं मत्सम्बन्धभात् न भवेत् इति कृत्वा दूरगमनं यदस्ति तदेव द्वेषः इत्युच्यते. एवञ्च अभिनिवेशस्य लक्षणमाह, अभिनिवेशः स्वरसवाही विदुषोऽपि तथारूढः अभिनिवेशः. स्वरसवाही, एतत् केनापि किमपि निरोद्धुं न शक्यते, स्वरसतः स्वभावतः इत्यर्थः. स्वरसवाही इत्युक्ते स्वभावतः वहति, कोऽपि तद् निवारयितुं न शक्नोति. यथा सूर्यस्य कान्तिः, सूर्यस्य किरणाः स्वभावतः वहन्ति, स्वरसवाहिनः भवन्ति, प्रतिबन्धादिकं कर्तुं न शक्यते. एवमेव वातादिकं प्रतिबन्धः कर्तुं न शक्यते मध्ये, एवमेव नदीप्रवाहादिकं मध्ये प्रतिबन्धादिकं कर्तुं न शक्यते, स्वरसवाही इत्यर्थः. स्वरसवाही विदुषोऽपि तथारूढः, तथारूढः इत्युक्ते एवं दृढरूपेण रूढः अभिनिवेशः. तत् उदाहरणं किमस्ति इत्युक्ते, पश्यन्तु, पूर्वपूर्वजन्मानुभूतस्मरणदुःखानुभववासनाबलात् भयरूपः समुपजायमानः शरीरविषयादिर्मम वियोगो मा भूत् इति अन्वहम् अनुबन्धरूपः. अस्माकं शरीरादिषु विषयेषु च, शरीरं तत्सम्बन्धिग्रहादिषु च, शरीरस्य पश्यन्तु, शरीरमपेक्षितं, शरीरस्य किमपेक्षितं, वस्त्रादिकमपेक्षितं, वस्त्रस्य उपरि
शयन शय्यादिकम् अपेक्षितं शय्यादिकं रक्षणीयं चेत् गृहम् अपेक्षितम् एवञ्च शरीरं वस्त्रं शय्यादिकं गृहञ्च इत्येतत् सर्वं यदस्ति तत्सर्वं तस्मिन् सर्वेषु वस्तूनि अभिनिवेशः अस्ति अस्माकम् एतत् मम इव भवेत् एतत् मम एतेन सह मम वियोगः कदापि न स्यात् सर्वदैव मम एतत् मे स्यात् एतत् शरीरं कीदृशं वा भवतु तादृशं शरीरं त्यक्त्वा कोऽपि गन्तुम् इच्छति वा एतत् शरीरं मे स्यात् एतत् शरीरम् अत्यन्तं सुन्दरमस्ति रमणीयमस्ति एतत् त्यक्त्वा गन्तुं न शक्नोमि इति किमर्थमिति चेत् पूर्वस्मिन् जन्मपि अनुभूतं यद् मरणदुःखमस्ति तद्दुःखानुभववासना अधुनापि वर्तते सर्वेषामपि अत एव पूर्वजन्मसु अनुभूतानां मरणदुःखानाम् अनुभववशात् वासनाबलात् तद्भयं यज्जायते तद्भयेन अस्य वियोगो मा भूत् इति सर्वदा चिन्तयति अस्य शरीरस्य वियोगः मे कदापि न स्यात् इति यत् चिन्तनमस्ति एतत् अनुबन्धः अनुबन्धः नाम तस्मिन् विषये प्रीतिविशेषः शरीरे प्रीतिविशेषः वियोगः मा भूत् इत्येतादृशः प्रीतिविशेषः अनुबन्धाय अस्ति स एव अभिनिवेशः इति नाम तस्य तथा रूढः इत्युक्ते अत्यन्तं दृढः एषः कोऽपि तत् निवारयितुं न शक्नोति अत एव न केवलं शरीरे शरीरे शय्यादिषु गृहादिषु विषयेषु अपि अस्ति तत् एतद् एतद् गृहं सर्वदैव स्यात् एतद् नगरं सर्वदैव मे स्यात् बेङ्गलूरु त्यक्त्वा अहं न गच्छामि गन्तुं नेच्छामि किमर्थं बेङ्गलूरुनगरे एव वस्तुम् इच्छामि एवं विरहं विरहभावनया दूरं गन्तुं यः अनुबन्धरूपः सम्बन्धः अस्ति सः अभिनिवेशः इत्युच्यते एतत् कस्य वर्तते इत्युक्ते सर्वस्यैव कोऽपि अत्र न त्यक्तः कः आक्रमेः ब्रह्मपर्यन्तं क्रिमिमारभ्य सामान्यः क्रिमिरपि एतादृशं शरीरं त्यक्तुं नेच्छति भागवते एका कथा वर्तते कश्चन क्रिमिरासीत् क्रिमेः शरीरे व्रणादिकं जातं तदुपरि कस्यचित् यानस्य चक्रं गतं तदानीं क्रिमिः तत्र क्रिमिं दृष्ट्वा वेदव्यासः कथयति अय्यो किमर्थं भवान् एतत् क्लेशम् अनुभवति भयम् अनुभवति भवता शरीरे व्रणादिकं जातमस्ति भवान् एतत् शरीरं त्यज अहं भवते अत्यन्तं सुन्दरं रमणीयं शरीरं त्यज दास्यामि येन भवान् सुखी सम्भवति इति तदानीं सः क्रिमिः वेदव्यासं कथयति भवान् यदि किमपि दातुं समर्थश्चेत् अस्मिन्नेव शरीरे मम सर्वसौभाग्यं ददातु एतत् शरीरं त्यक्त्वा अहं गन्तुं नेच्छामि इति कथयति एवञ्च सः तस्मिन्नेव शरीरे तस्य सर्वसौभाग्यानि दत्त्वा तं क्रिमिं महाराजं कृतवान् इति अपि कथायां श्रूयते सः महाराजः क्रिमिः महाराजा भवति राज्यं शासति तस्मात् राज्यशासनमपि करोति सः तस्मात् क्रिमिशरीरमपि अप्रियं न भवति क्रिमिशरीरेपि एतत् शरीरस्य मये वियोगो मा भूत् इति अनुबन्धः तत्रापि भवति स एव अभिनिवेशः सः अभिनिवेशः तथा रूढः विदुषोपि तथा रूढः विदुषोपि इत्युक्ते विद्वानपि एतस्मात् ज्ञानन्नपि अर्थात् यस्य परिज्ञानमस्ति एतत् शरीरम् अनित्यम् एतत् शरीरम् अशुचि एतत् शरीरं दुःखम् एतत् शरीरम् अनात्मा इति शरीरे विषये अशुचित्वज्ञानमस्ति अनित्यत्वज्ञानमस्ति तथा अनात्मज्ञानमस्ति दुःखरूपमिति ज्ञानमस्ति तथापि शरीरे अनात्मभ्रम शरीरे अस्माकं प्रीतिः न गच्छति अनुबन्धः न गच्छति एष एव अभिनिवेशः इति तथैव विदुषोऽपि जानतः अपि पुरुषस्य ज्ञानं नास्ति इति अर्थः ज्ञानमस्ति तथापि तद्बलादपि न गच्छति तादृशः यः अनुबन्धविशेषः सः उच्यते अभिनिवेशः इत्युच्यते सः अपि निमित्तमन्तरेण प्रवर्तमानः निमित्तमन्त्रेण प्रवर्तमानः इत्युक्ते तस्यापि तत्र निमित्तं किमपि नापेक्षितं सर्वदा तत्र दृढमूलः भवत्येव तथा रूढः इत्युक्ते स्वरसवाहि इत्यर्थः तत्र निमित्तं किमपि निमित्तमस्ति इत्यतः न प्रवर्तते स्वरसतः प्रवर्तते स्वरसवाहि निमित्तमन्त्रेण प्रवर्तमानः विदुषोऽपि ब्रह्मपर्यन्तमपि विद्यमानः तथारूढः इत्युक्ते अनुबन्धरूपः एतादृश अनुभव अभिनिवेशाख्यः क्लेशः
ಅಂತಿಮ ಕ್ಲೇಶ ಇತ್ಯಂ ರೂಪೇಣ ತದೇವಂ ವ್ಯುತ್ಥಾನಸ್ಯ ಕ್ಲೇಶಾತ್ಮಕತ್ವಾತ್ ಏಕಾಗ್ರತಾಭ್ಯಾಸ ಕಾಮೇನ ಪ್ರಥಮಂ ಕ್ಲೇಶಾಃ ಪರಿಹರ್ತವ್ಯಾಃ. ಸರ್ವಪ್ರಥಮಂ ಅಭ್ಯಾಸ ಕಾಮೇನ ಏಕಾಗ್ರತಾಂ ಯಃ ಅಭ್ಯಸ್ತುಂ ಇಚ್ಛತಿ, ಏಕಾಗ್ರತಾಂ ಯೋಗಂ ಯಃ ಪ್ರಾಪ್ತುಂ ಇಚ್ಛತಿ ತೇನ ಪುರುಷೇಣ ಪ್ರಥಮಂ ಏತೇ ಕ್ಲೇಶಾಃ ಪರಿಹರ್ತವ್ಯಾಃ ಭವಂತಿ, ನಿವರ್ತನೀಯಾಃ ಭವಂತಿ. ಯತಃ ವ್ಯುತ್ಥಾನ ಕಾಲೇ ವ್ಯುತ್ಥಾನ ಭೂಮೌ ಚಿತ್ತಸ್ಯ ಏತೇ ಕ್ಲೇಶಾಃ ಭವಂತೇವ, ಏಕಾಗ್ರತಾಯಾಂ ಸಮಾಧೌ ಚ ಏತೇ ಕ್ಲೇಶಾಃ ನ ಭವಂತಿ. ತಸ್ಮಾತ್ ಯೇ ಸಾಧಕಾಃ ಏಕಾಗ್ರತಾಂ ಸಂಪಾದ್ಯ ಸಮಾಧಿಂ ಸಂಪಾದಯ ಇಚ್ಛಂತಿ ತೈಹಿ ಏತೇ ಕ್ಲೇಶಾಃ ವಾರಣೀಯಾಃ ಯ ಭವಂತಿ ಇತಿ. ಏಕೈಕಸ್ಯ ಕ್ಲೇಶಸ್ಯಾಪಿ ಪೃಥಕ್ ಲಕ್ಷಣಂ ಅತ್ರ ಸಂಪಾದಿತಂ. ಏವಂಚ ಅತ್ರ ಏತದನಂತರಂ ಗಚ್ಚಾಮಃ ಶ್ವಃ ಆರಭ್ಯ. ಅದ್ಯ ಮಹಾನ್ ಕಾಲಃ ವೀತಃ. ಕೋಪಿ ಪ್ರಶ್ನಃ ಅತ್ರ ಅಸ್ತಿ ಚೇತ್ ಅಥವಾ ಚರ್ಚಾಧಿಕಂ ಅಸ್ತಿ ಕರ್ತುಂ ಶಕ್ನುಮಃ. ಕನಕವಲ್ಲಿ ಪೃಚ್ಛತು. ಮಹೋದಯ ಮಹೋದಯ ವದತು. ಅಭಿನಿವೇಶ ಇತಿ ಯದಿ ವದಾಮಃ ಶ್ರೂಯತೆ ಖಲು? ಶ್ರೂಯತೆ. ಅಭಿನಿವೇಶ ಇತಿ ವದಾಮಃ, ನಿವೇಶ ಇತಿ ಕಿಂಚಿತ್ ಸಂಚಯನಂ ಅಸ್ತಿ, ಕಿಂಚಿತ್ ಅಸ್ಮಾಕಂ ಸಮೀಪೆ ಯತ್ ಕಿಮಪಿ ರಾಶಿಃ ಅಸ್ತಿ ತದೇವ ನಿವೇಶ ಇತಿ ಉಚ್ಯತೆ ಖಲು. ತದರ್ಥೆ ಇನ್ ಟರ್ಮ್ಸ್ ಆಫ್ ಸೇವಿಂಗ್ಸ್ ಇತಿ ಅರ್ಥೆ ಯದಿ ಅಭಿನಿವೇಶ ಅತ್ರ ಯೋಗದರ್ಶನೆ ಅರ್ಥ ಕಥಂ ಗ್ರಹಣೀಯಂ ಕರ್ತುಂ ಶಕ್ನುಮಃ ವಾ? ಪಶ್ಯಂತು, ಅಭಿನಿವೇಶ ಸಂಸ್ಕೃತೆ ಶಬ್ದಾನಾಂ ವ್ಯುತ್ಪತ್ತಯಃ ನಾನಾ ರೂಪೇಣ ವಕ್ತುಂ ಶಕ್ಯಂತೆ. ಅತ್ರ ವಿಷಧಾತುಃ. ವಿಷಧಾತು ನೀ ಅಭಿ ನೀ ಇತ್ಯುಪಸರ್ಗಪೂರ್ವಕಾತ್ ವಿಷಧಾತೋಃ ಅಚ್ ಪ್ರತ್ಯಯ ಕೃತೆ ಅಭಿನಿವೇಶ ಇತಿ ಶಬ್ದಃ ನಿಷ್ಪದ್ಯತೆ. ಅಭಿ ನೀ ವಿಷ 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 ಇತ್ಯುಕ್ತೆ ಸಂಬಂಧ, ನಿವಿಷ ಇತ್ಯುಕ್ತೆ ನಿವೇಶನ, ರಾಶಿ ಇತಿ ಅರ್ಥ, ನಿವೇಶನ ಇತ್ಯುಕ್ತೆ ಸ್ಥಾಪನ. ಅಭಿ ದೃಢತೆಯ ಸ್ಥಾಪನ ಅರ್ಥಾತ್ ಮನ ತತ್ರ ಕಸ್ಮಿಂಶ್ಚಿತ್ ವಸ್ತು ವಿಶೇಷೇ ಮಮ ದೃಢತಯಾ ಮನ ಮಮ ರಾಗ ವಿಶೇಷ ಅಸ್ತಿ ಸೈವ ಅಭಿನಿವೇಶ. ಉಪನಿಷದ್ವತ್ ನೀ ನೀ ಪ್ರತ್ಯಯ ತತ್ರಪಿ ವರ್ತತೆ ಖಲು? ಉಪನಿಷತ್ ಉಪನಿಷತ್ ಇತ್ಯತ್ರ ಅಸ್ತಿ ಅಭಿನಿವೇಶ ಸರ್ವೇ ಸಮಾನ. ನೀ ಇತ್ಯುಕ್ತೆ ತತ್ರ ವಿಶೇಷೇಣ ಸಮೀಪೆ ವರ್ತತೆ ಇತಿ. ಅತ್ರಾಪಿ ಅತ್ರಾಪಿ ನೀ ಇತ್ಯುಕ್ತೆ ತತ್ರ ಇತ್ಯರ್ಥ. ತತ್ರ ಸಮೀಪೆ ವರ್ತತೆ ಸಮೀಪೆ ವರ್ತತೆ ಅತ್ರ ನಿವೇಶ ಇತಿ ರಾಶಿ ಇತಿ ಅರ್ಥಃ. ಅಪಿತು ಅಭಿ ದೃಢ ರೂಪೇಣ ಮನಸಃ ತಸ್ಮಿನ್ ಸ್ಥಾಪನಂ ಇತ್ಯರ್ಥ, ಶರೀರೇ ಸ್ಥಾಪನಂ. ಅಸ್ತು. ನಿವೇಶ ಇತ್ಯುಕ್ತೆ ಸ್ಥಾಪನಂ ಇತ್ಯರ್ಥ, ನ್ಯಾಸಃ ಇತ್ಯರ್ಥ. ಉಂಡವೇ ಸರ್ ಐಪಂಗನ ಮಹೋದಯ. ಮಹೋದಯ ಉಚಿತ. ಮಹೋದಯ ಅಶೀರ್ ಅನಾತ್ಮನಿ ಉಕ್ತಂ ಖಲು ಮಹೋದಯ? ಅನಾತ್ಮನಿ ಇತ್ಯುಕ್ತೆ ಶರೀರದ ಆತ್ಮ ಭವತಿ ಖಲು ಮಹೋದಯ? ಶ್ರೂಯತೆ ವಾ? ಜ್ಞಾತಂ ಜ್ಞಾತಂ, ಶರೀರೇ ಆತ್ಮ ಭವತಿ ಪರಂತು ಶರೀರಮೇ ಆತ್ಮ ಭವತಿ. ಸತ್ಯ ಸತ್ಯ. ಅನಾತ್ಮನಿ ಆತ್ಮ ಭ್ರಮ ಇತ್ಯುಕ್ತೆ ಶರೀರೇ ಆತ್ಮ ಅಸ್ತಿ ಇತಿ ಶರೀರೇ ಆತ್ಮ ಅಸ್ತಿ ಪರಂತು ಶರೀರಮೇ ಆತ್ಮ ಇತಿ ಭ್ರಮ ಅನಾತ್ಮನಿ ಆತ್ಮ ಭ್ರಮ. ಏತ ಶರೀರಂ ಅಹಮೇವ ನತು ಶರೀರೇ ಅಹಂ ಅಸ್ಮಿ ಇತಿ ಭ್ರಮ ಭ್ರಮ ನ ಭವತಿ ಸಾ. ಅತ್ರ ಏ ಅಭಿನಿವೇಶ ಇತಿ ಪದಃ ಯೋಗಶಾಸ್ತ್ರೇ ಕಶ್ಚಿತ್ ಪರಿಭಾಷಾ ಶಬ್ದಃ ಇತಿ. ಪರಿಭಾಷಾ ವಾಚಸ್ಪತ್ಯ ಕೋಶಂ ಅಪಿ ಅತ್ರ ಯೋಗಶಾಸ್ತ್ರಸ್ಯ
अत्र अतएव अभिनिवेश इति शब्दानां व्युत्पत्तिः न वर्णनीया. भवन्तः वर्णयितुम् इच्छन्ति, वर्णयितुं तत्र अवकाशः अस्ति, तत् मया दर्शितं. परन्तु व्युत्पत्त्या अस्य अर्थः न उक्तः, अपि तु अभिनिवेशशब्दः. एते सर्वे शब्दाः पारिभाषिकाः एव, तत्तच्छास्त्रे प्रयुक्ताः पारिभाषिकाः शब्दाः. तदेव वाचस्पत्या कोशे अपि योगशास्त्रस्य निरूपणम् एव दत्तम्. अत एव द्वेषः इत्युक्ते लोके विद्यमान, लोके अनुभूयमानः द्वेषशब्दः अत्र न प्रयुक्तः. दिस् इस् टेक्निकल्. रागः, द्वेषः, अस्मिता, अभिनिवेशः इति शब्दाः लोके अन्यत्र प्रयुज्यमानाः एव अत्र न प्रयुक्ताः. अत्र प्रयुक्ताः लोके प्रयुज्यन्ते कदाचित्, परन्तु एते शब्दाः पारिभाषिक अथवा लक्षण, एतेषाम् अर्थानां लक्षणम् अत एव उक्तं. लक्षणद्वारा अस्माकम् अर्थः स्वीकर्तव्यः, न तु शब्दद्वारा एवम् अर्थः इति गृहीतः अहं लोके एवं व्यवहरामि. व्यवहारद्वारा अस्य अर्थवर्णनं कर्तुं न शक्यते. अन्यदेकं किञ्चिदहं वक्तुम् इच्छामि. अविद्यां त्यक्त्वा अस्मिता रागद्वेष अभिनिवेशः इत्यत्र भवन्तः सम्बन्धं पश्यन्तु. प्रथमम् अतस्मिन् तद्बुद्धि अविद्या, यत् तन्नास्ति तत्र तत् तादृशी बुद्धिर्भवति चेत् अविद्या, तत् स्वभावविशेषः. अर्थात् अविद्या यस्य जायते तस्य अनुवर्तते. तदनन्तरं प्रथमक्लेशः कुत्र भवति इत्युक्ते अहम् अस्मीति, अर्थात् अहङ्कारे अहङ्कारः, अहमस्मि, अर्थात् अन्तःकरणवस्तुनि अहमेव, अन्तःकरणाय अन्तःकरणस्य आत्मनश्च भेदग्रहणं तत्र न भवति. अहमस्मीति यः अनुभवति अहङ्कारः यदा उत्पन्नः, तदनन्तरं ममकारः च, अहङ्कारममकारयोः विस्तारः एव अस्मिता अभिनिवेशयोः. अहङ्कारः अस्मिता, अहङ्कारेण अभिनिवेशः अर्थात् ममता. एवञ्च लोके अहन्ता ममता इति, अहङ्कारः ममता इति यदुच्यते तत् शास्त्रे अस्मिता अनन्तरं अभिनिवेशः ममता, मम बुद्धिः अर्थात् मम सम्बन्धः. सम्बन्धोत्पादनार्थं मध्ये रागद्वेषयोः ग्रहणं. सम्बन्धः कथं जायते इत्युक्ते रागवशात् सम्बन्धो जायते. अर्थात् अहमिति यः जानाति तद्वारा रागवशात् ममत्वबुद्धिं सम्पादयति, द्वेषवशात् इदन्न मम इति सम्पादयति. तस्मात् अभिनिवेशस्य सम्बन्धः कथं जायते, रागद्वेषयोः कारणतः भवति. अस्मिता न भवति चेत् रागः अपि न भवति, एतदपि द्वेषः अपि न भवति, अभिनिवेशः अपि न भवति. अभिनिवेशः वासनारूपः, संस्काररूपः, तत्तु चलत्येव, कोऽपि वारयितुं न शक्नोति. अस्मिता तावत् प्रकृतेः वशात् अस्मिता जाता. प्रकृतिः यदा मन अन्तःकरणस्य च आत्मनश्च सम्बन्धो जातः तदानीमेव अस्मिता जाता. अस्मितायाः अनन्तरं रागद्वेषकारणतः अभिनिवेशः जातः. एतावत्पर्यन्तमेव अभिमानः, तदनन्तरं सर्वे भ्रमाः जायन्ते. एवञ्च अहङ्कारः ममता च इत्येतद्वयम् अत्र व्याख्यातम्. अत्र अभिनिवेशः मोह इति, तद् मोह एव, मोह नाम ममत्वबुद्धिः. अत एव खलु अहं, मम इदानीं शरीरं सर्वदा भवति, इदं कदापि मत्तः दूरं न गच्छतु, ममैव सर्वदैव ममैव स्यात्, इदं ममैव स्यात् सर्वदा. अत एव शरीरं त्यक्तुं नेच्छति, गृहं त्यक्तुं नेच्छति, इदं ममैव स्यात्, इदं गृहं सर्वदा ममैव स्यात् इति बुद्ध्या सः गृहं त्यक्तुं नेच्छति. अभिनिवेशः ममत्वबुद्धिरेव अभिनिवेशः. इदं मम, अहं मम. धन्यवादः. अस्तु, धन्यवादः सर्वेषाम्. अन्यः कोऽपि अस्ति वा प्रष्टुं प्रष्टुं? डिवोटेड् आर् डिवोटेड् टु आर् इण्टेण्डेड् टु इस् वाट् डिक्शनरि सेस्. तर्हि
अद्यतनं व्याख्यानं समापयामः. धन्यवादः. काले वर्षतु पर्जन्यः पृथ्वी सस्यशालिनी देशोऽयं क्षोभरहितः सज्जनाः सन्तु निर्भयाः. धन्यवादः. धन्यवादः. धन्यवादः महोदय.